ఈరోజు సనాతన పద్ధతిలో జన్మదినోత్సవం జరుపుకుంటున్న యావత్ మందికి ఈరోజు సనాతన పద్ధతిలో వివాహ వార్షికోత్సవం జరుపుకుంటున్న మందికి వేదమాత యొక్క ఆశీష్యులు అనేక అనేక శుభాభివందనములు ఆశీర్వచనం ఓం శతరదో వర్ధమాన ఇగమో భవతి

ओम पूर्णापश्चादुत पूर्णापुरस्तादुन्मद्यत पूर्णमासे जिगाया स्याम देवा अधि संवसंत उत्तवे नाक इहमादयंतां यत्ते देवा अध दुर्भाग धे जमपावास्ये संवसंतो महित्वा सानो यज्यम्पि रजन्नो धेह सुभगे सुभीरं निवेशनीयसङ्गमनीवसूनां विश्वारूपाणि वसून्यावेशजन्ति सहस्रपोषकं सुभकारणसनवर्चसा संविधार श्रियमेवावरुन्धे शीते भाते क्षेमो वैराष्ट्रस्य शीतो वातः क्षेममेवावरुन्धे शतमानं भवति शता जुःपुरुषः शतेन्द्रिज आयुष्येवेन्द्रिजे प्रतिष्ठति श्रियःकान्ताजकल्याणनिधजे निधजेऽर्धिराम् श्रीवेङ्गणनिवासाय श्रीनिवासाय मङ्गलम्